नमस्कार भक्त हो, श्री स्वामी समर्थ। आज आषाढी एकादशी निमित्त हा मंत्र नक्की ऐका, कारण हा मंत्र खूप चमत्कारिक मंत्र आहे। या मंत्रामुळे तुमच्या सर्व इच्छा पूर्ण होतील आणि वारी केल्याचे पुण्य प्राप्त होईल। तुमच्या आयुष्यामध्ये काही अडथळे असतील, तुम्हाला सतत काही संकटे येत असतील, कोणत्याही कामात यश मिळत नसेल, मुलांची पतीची प्रगती होत नसेल, घरामध्ये नकारात्मकता असेल, तर तुम्ही हा एकदम प्रभावी असा पांडुरंगांचा मंत्र नक्की ऐका। आजचा दिवस श्री विठ्ठल रुक्मिणींच्या भक्तांसाठी अत्यंत महत्त्वाचा मानला जातो। या दिवशी श्रद्धा, भक्ती आणि नामस्मरणाने विठ्ठलरायाची उपासना केल्याने मनाला शांती, घरात सुख समृद्धी आणि जीवनात सकारात्मक ऊर्जा प्राप्त होते। आज आपण श्री पांडुरंग विठ्ठलांचा अत्यंत पवित्र मंत्र एकाग्र मनाने आणि पूर्ण श्रद्धेने म्हणणार आहोत। मंत्र सुरू करण्यापूर्वी श्री विठ्ठल रुक्मिणी मातेचे स्मरण करा, डोळे बंद करा आणि मन शांत ठेवा। चला तर मग भक्तिभावाने श्री विठ्ठलांच्या दिव्य मंत्राचा जप सुरू करूयात। जय हरी विठ्ठल। श्री वत्संधारेण वक्षे मुक्ता मालाक्षराक्षरम्। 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 श्री वत्संधारेण वक्षे मुक्ता मालाक्षराक्षरम्।
श्रीवत्सन्धारयन् वक्षे मुक्ता मालाक्षराक्षरम् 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 श्रीवत्सन्धारयन् वक्षे मुक्ता मालाक्षराक्षरम्
श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम्
श्रीवत्सन्धार्येण वक्षे मुक्तामालाक्षराक्षरम् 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 श्रीवत्सन्धार्येण वक्षे मुक्तामालाक्षराक्षरम्
श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् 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 श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम्
श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम्
श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम् श्रीवत्सन्धारेण वक्षे मुक्ता मालाक्षराक्षरम्